ॐ श्रीविष्णुशास्त्रनामस्तोत्र शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विस्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्यानगम्यं वन्दे विष्णुं भवभयहरम् सर्वलोकैकनाथम् ॐ श्रीपरमात्मने नमः अथ श्रीविष्णुसहस्रनामस्तोत्र यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानादिभूताय वूवृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे वयसम्पायनुवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वसः युधिष्ठिरः सान्तनवं पुनरेवाभ्यवासत युधिष्ठिरौ उवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् स्तुवन्तः कं कमर्चन्ता प्राप्नुयुर्मानवः शुभं को धर्मः सर्वधर्माणां भवता परमो मता किं जपन्मुच्यते जन्तुर्जन्मसंसारवन्दनाद्भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नामसहस्रेण पुरुषा सततोत्थिता तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन स्वन्नमस्यजमस्वे च अनादिदिन विष्णु सर्वोकमहेशर लोकाधक्ष्यम लोका स्वन्नीदुखादिगो भवे ब्राह्मण्यम सर्वधर्म लोकाना कीर्तिवर्धन लोकनाथ महदूत सर्वूतभवोद्भवन ये समय सर्वधर्माण धर्मोधिगतमो यद्भक्त्या पुण्डरीकाक्षं स्तैर्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो पिता यहाँ सर्वाणी भूतायुगाग प्रल यानर युगक्ष जगन्नाथ से भूपते विष्णोर्नाम सहस्रम मे शृणु पाप वयापहम ये ना गौड़ा विख्याता महात्मन ऋषि भीपरीगिता वक्षा विभूत ओ विस्व विष्णुर्वटकारो भूतभव्यभवत्भु भूतकृत भूतभज भूतात्मा भूतभावन भूतात्मा च मुक्ता पुरसा साक्षी क्षेत्रोंक्षरव योग विदा नेता पुरुषेश्वरः नारसिंहवपु श्रीमान् केशवापुरुषोत्तमः सर्वशर्वशिवस्तानुर्भूतादीनिधिरव्यय संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूशम्भुरादित्यः पुष्पराक्षो महास्वनः अनादिनिदनो धाता विदाता धातुरुत्तमः विश्वकर्म मनुस्तविष्टस्तविरो ध्रुवः आग्राह्य शाश्वता कृष्ण लोहिताक्षप्रतर्दनः प्रपुधश्रिगमुग्दाम पवित्रं मङ्गलं परम् ईशानः प्राणदप्राणो ज्येष्ठः श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अह अहसंवस्वरो व्यालः प्रत्ययः सर्वदर्शनः अज सर्वेश्वरसिद्धः सिद्धिसर्वादिरुच्यतः वृषाकपि वृषाकपीरमे आत्मा सर्वयोगिविनिःसृतः वसुर्वसुमनाः सत्यः समात्मा संमितः सम पुण्डरीकाक्षो वृषकर्मा व्रश वृषाकृतिः रुद्रो मौसिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः सर्वगसर्वविद्वानुविश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः क्रता क्रता चतुरात्मा सुधर्माध्यक्षता चतुर चतुर्दृष्ट चतुर्व्यूहदृष्टचुर्भुज राजिष्णुर्भोजनम भोक्ता सहिष्णुर्जगदादीज अन घो विजयो जेता पुनर्वसु उपेन्द्रो वान प्राशुरमो शुचिजिता अतीन्द्र संग्रह सर्गो नियमो यम वेद्यो वैद्यः सदा योगी माधवो मधुः अतीन्द्रयो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः मेयात्मा महादृधिक् महेश्वासो महीभरता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिरदमनो हंस सुपर्णो भुजगोत्तमः हिरण्यनाभः सद्भाः पद्मनाभः प्रजापतिः अमृत्यो सर्वदृक्सिंहः सन्दाता सन्धिमान् स्थिरः अजो दुर्मर्षणशास्ता विसृतात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिष सृग्विवाचस्पतिरुदारदिः श्रीमान् न्यायो नेता समीररणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्ता सम्प्रमर्दनः अह संवर्तको वह्निरनिलोदरणीधरः सुप्रसादप्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सत्कर्ता सत्कृता साधुर्जनुर्नारायणो नरः असङ्ख्ययो प्रमेयात्मा विशिष्टाशिष्टिकिच्छुचिः सिद्धार्थसिद्धसङ्कल्पसिद्धिदासिद्धिसादनः मृषायि वृषभो विष्णुर्वृषपरवार्सोदरः वर्धनो वर्धमानश्च विविक्तस्मृतिसागरः सुभुजो दुर्दरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहदुरूपा शिपिविष्टाप्रकाशनः ओजस्ती जो द्वितीयरह प्रकाशात्मा प्रतापनह रिद्धस्पक्ष्टाक्षरों मंत्रास चंद्रांश और भास करत्युते ही अम्ब्रिशासुद बोवानु सासबिंदु सूर्यश्वरह अवसधम जगतासे तो सत्यधर्म पराक्रमह बहुत भव्यभवन नाथह भवनह पावनों नलह काम कृतकांतह कामह काम प्रदाह प्रभु युगादिकृयुगावर्तो मासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित इष्टो विशिष्टः शिष्टेष्टः शिखण्डीनहुसो वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहुर्महीधरः अच्युत प्रथितः प्राणः प्राणदोवासवानुजः अपां निधीरधिष्ठानाम प्रतिष्ठितः स्कन्धः स्कन्दधरोधुर्यो वरदो वायुवाहनः वासुदेवो बृहद् भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः सूरः सौरीजनीश्वरः अनुकूलः सतावर्तः पद्मीपद्मनिवीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्वः शरीरभृत् महृद्धिरुद्धो वृद्धात्मा माहक्षोगरुणध्वजः अतुल सर्वो भीमः समयोग्यो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः विक्षरोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भव क्षोपणो देवः श्रीगर्वपरमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थानः स्थानदो ध्रुवः परर्धि परमस्पष्टः पुष्ट सुवेक्षणः रामो विरामो विरजो मार्गो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणः प्राणदः प्रणवप्रथुः हिरण्यगर्वः शत्रोघ्नो व्याप्तो वायुरधुक्षजः परिग्रह। परमेष्टिपरिग्रह उग्रसंबस्वरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरिस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विर्णस्तविष्टो भूधर्मयोपो महामखः नक्षत्रनेमिर्नक्षत्रे क्षमः क्षाम समीहनः यज्ञो महेज्ञश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुवृता सुमुखसूक्ष्मा सुगोसा सुगदः सुहृद् मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापन स्ववसो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सरो वत्सी रक्तगर्भोधनेश्वरः धर्मदुगुब्धर्मकृद्धर्मे सदसदक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विदाता कृतलक्षणः गविस्तिनेमि नेमि सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृतभोक्ता भुत भुत कपीन्द्रो भूरिदक्षिणः सोमपोमृतपसोमा पुरोजितपुरुषत्तमः विनयोजय सत्यसन्धो दासार्ह सुम्पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो अम्भोनिधिरन्तात्मा महोदधिशयोऽन्तकः अजो महारः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनोनन्दः सत्यधर्मा त्रिविक्रमः महर्षिकपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदश्रीदशाध्यक्ष्यो महाशृङ्गकृतान्तकृतमाहावराहो गोविन्दः सुसेणः कनगाङ्गदी गुय्यो गवीरो गहनो गुप्तश्चक्रगदाधरः वेदाः स्वाङ्गोजितः कृष्णो दृढः शङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्पराक्षो महामनाः भगवान् भगहानन्दीवनमालीहलायुधः आदित्यो ज्योतिरादित्यसहिष्णुरगतिसत्तमः सुधन्वाखण्डपरशुरदारुणो द्रविणप्रदः दिविस्पृक् सर्वदिव्यासो वाचस्पतिरयो निजः त्रिसामासामगासामनिर्वाणम्बीजसम्भिषक सक। संन्यासकृच्छमाशान्तो निष्ठाशान्तिः परायणं सुवाङ्गशान्तिदः सृष्टा कुमुदकुवलिशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्तिनवृत्तात्मा संक्षिप्ता क्षेमकिच्छिवः श्रीवत्सत्साहीवास श्रीपति श्रीमता श्रीधर श्रीशः श्रीनिवास श्रीनिधिश्रीवाबन श्रीधर श्रीकश्रेय श्रीम्ल्लोकत्रश्रय स्वक्ष सतानंद नज्योतिगणेशर विजिदात्मा विधेयत्मा सत्कर्तिश्चि संशय उदीर्ण सर्वतक्षुरक्ष शाश्वत स्थि भूषयो भूषणो भूतर्विशोकः शोकनासनः अर्चिस्मानुचिताकुम्भो शुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रतिरतः प्रद्युम्नोमितविक्रमः कालिनेमि निहावीरः सौरीसूरजलेश्वरः त्रिलोकात्मा त्रिलोकेशः हरिः कामदेवः कामपालः कामी कामीकान्तः कृतागमः अनिर्देश्य नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृतब्रह्मा कृतब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो <ANA Parliament> ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महा महाहविः स्तव्यः स्तौ प्रियस्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यापुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठ संनिवासा सुयामुनः भूता वासो वासुदेव सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः सत्मूर्तिः सताननः एको नैकः सवः कः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गती वीरहाविषमाशून्यो अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृतस्वमेधामेधजोधन्यसत्यमेधाधराधरः तेजोवृषोधर सर्वशस्त्रभृताम्बरः प्रग्रह्यो निग्रहो व्यग्रो नयकसिंहौ गताग्रजः चतर्मूर्तिर्बाश्शतूहति चतुर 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 चुरात्मा चतुर्भुर्ेद चतुर विदा सवर्त निवृत्तात्मा दुर्जयो दुरीति क्रम दुर्लभो दुर्गमो दुर्गो दुरावासो दुरा लोकसारंग इंद्रकर्मा महाकर्मा कृतकर्मा उद्भव सुन्दर सुन्दर रत्ननाभः सुलोचनः अर्को वाचसना शृङ्गि जयन्त सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीवरीश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दर कुन्दः पर्जन्य पावनो नीलः अमृतासोमृतवपुः सर्वज्ञ सर्वतोमुखः सुलभा सुव्रतासिद्धत्रुजिच्छत्रुदापनः नयो घ्रो दुम्बरो स्वस्थश्चाडूरान्धनिषूदनः सहस्रार्ची सप्तजिह्वा सप्तेदा दासप्तवाहन अमूर्तिरन्घोचिन्त्यो भयकृतभयनाशनः अणुर्बृहत्विषूलौ गुणनिर्भिन्निर्गुणो महान् अदृत स्वदृत स्वास्य प्रागवंशो वंशवर्धनः भारभृत्कथितो योगी योगीश सर्वकामदः आश्रमश्रमणक्षामा सुपर्णो वायुवाहन धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजित सर्वसहो नियन्ता नियमो यमः सत्त्वान् सात्विकसत्यसत्यधर्मपरायणः सत्य अभिप्राहुरा प्रियतिवर्धन विहाय सकतिर्ज्योतिचिर्ग भुग विभु रविर्विरोचना सूर्य सविता रविलोचन अनोहुत भुगभोक्ता भुग सुखदो नैकजो ग्रज असदाषि लोकाष्टानभुत सनात्सनातनतम कपिल कपिरप्यय स्वस्तिदा स्वस्ति कृतस्वस्ति स्वस्ति भुक् स्वस्ति, स्वस्ति, स्वस्ति दक्षिणः अरौत्र चक्री विक्रमीर्जितशासनः शब्दात्तिकः शब्दशः शिशिरसर्वरीकरः अक्रूरापेसलो दक्षो दक्षिणाक्षविडाम्बरः विद्यत्तमो वीतभया पुण्ड्यश्रवणकीर्तिनः उत्तारणो दुष्कृतिः पुण्ड्यो दुःस्वप्ननाशनः वीरहारक्षणसन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्वो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन जनमादर भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास ऊर्दुग सत्पथाचारः प्राणदप्रणवप्रणः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीविनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवःस्वस्तरुस्तारः सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञभुगयज्ञसादनः यज्ञान्तकृगुह्यमन् अन्नाद एव च आत्मयोनिः स्वयं जातो वैखान वैखानसामगायनः देवकीनन्दनसृष्टा सुदीक्षापापनाशनः शङ्कवृन्दकी चक्रेसारं धनुवा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुध सर्वप्रहरणायुध ॐ नम इति इदीदं कीर्तिनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्याना मशेषेण प्रकीर्तितं य इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयत् किञ्चित् सौमुत्रेह च मानवः वेदाङ्गो ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्योदरसमृद्ध क्षूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममथार्थी चार्थमाप्नुयात् कामान् प्राप्नुयात् कामीप्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्यसदोत्थाय शुचिस्तद्गतमानसः सह, सहस्रं वासुदेवस्य नाम्नमेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेय प्राप्नोत्यमुत्तमम् न भय क्वचिदाप्नोति वीर तेजस्व भवत्यरोगो दुतिवान बल रोगार्तो मुच्यते रोगा बद्धो मुच्येत बंधना भयान मुच्येत भीतस्तु मुच्येतापन्नापद दुर्गाण्यतीतरत्यासु पुरुष नित्यं भक्ति समन्वितः वासुदेवाश्रयो मृत्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनं न वासुदेवभक्तानामशुभं विद्यते क्वचित् जन्ममित्युजरा व्याधिभयं नैवोपजायते इमं स्तौमधीयानः श्रद्धाभक्तिसमन्वितः युज्येतामश्षा श्रीधरती न क्रोधो न चात्सर्य न लोभो न सुभामतिवतीपुण्याषोत्तम दोसचंद्राकक्षत्राखंदी सोभुर्महोदी वासुदेव से वीरेन् विद्रिता महात्म ससुरासुर गं क्षयक्षोरगराक्षसम जगद्वंशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरुच्यतः ऋषयापितरो देवामहाभूतानि धातवः जंगमा जंगम ममचेदम जगन्नारायणो द्वावम् योगो ज्ञानम तथा सांक्यम् विद्या हसिलपादिकरमचं वेदाहा सास्त्राणि विज्ञानमेतक्षरबम जनार्दनात् एको विश्रुण महेद्वूतम् प्रथक् भूतान्यने कस्यह भूतात्मा भुंते विश्वभुगप्ययह। इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेदिच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रवराप्ययं भजन्ति ये पुष्पराक्षं न तयान्ति पराभवम् ॐ श्रीमहाभारते सत्सहस्त्रायाम्